हीनेति सूत्रस्य उदाहरणं स्वीक्रियतां। साकटायनम् अनुवैयाकरणा। साकटायनम् अनुवैयाकरणा। वैयाकरणे अपकृष्टत्वं, साकटायने च उत्कृष्टत्वम्। अर्थात यादृशः विलक्षणः, यादृशवैलक्षण्यं व्याकरणविषये साकटायनस्य वर्तते, तादृशं वैलक्षण्यम् अन्येषु वैयाकरणेषु नास्ति इति द्योतयितुम् एव वाक्यप्रयोगः कृतः, साकटायनम् अनुवैयाकरणः। तत्र अनुशब्दः अत्र हीनत्वस्य अर्थात् अपकृष्टत्वस्य बोधकः। अपकृष्ट किमपेक्षया अपकृष्टत्वं? तर्हि साकटायन अपेक्षया अपकृष्टत्वं। कुत्र अपकृष्टत्वं? तो वैयाकरणेषु अपकृष्टत्वम्। एवं रीत्या साकटायननिष्ठ उत्कृष्टता निरूपिता अपकृष्टता अन्येषु वैयाकरणेषु। अतः अत्र हीनशब्दः अनुशब्दः अपकृष्टस्य रूपार्थ अपकृष्टा या क्रिया तद्क्रिया निरूपित संबंध विशेषस्य द्योतकः। एवञ्च अत्रापि अनुशब्दस्य कर्मप्रवचनीय संज्ञा, कर्मप्रवचनीय संज्ञकेन अनुनासः साकटायनिति प्रातिपदिकार्थस्य संबंधात् द्वितीया विभक्तिः जाता। चतुर्थं सूत्रं वर्तते कर्मप्रवचनीय संज्ञायाः उपोधिके च। अनेन सूत्रेण उपशब्दस्य पूर्वं विचारयन्तु। यत् अनुशब्दस्य कर्मप्रवचनीय संज्ञा अनुर्लक्षणे इत्यनेन सूत्रेण जाता, अथ च तृतीया इत्यनेन सूत्रेण भवति, अथ च हीने इत्यनेन सूत्रेण भवति, अथ च लक्षणेथं भूताख्यान भागवीप्सासु प्रतिपर नवः इत्यनेन सूत्रेण भवति। अतः अनुशब्दस्य कर्मप्रवचनीय संज्ञा सूत्रचतुष्टयेन भवति। सूत्रचतुष्टयेन जायमाना या कर्मप्रवचनीय संज्ञा, तत्र कर्मप्रवचनीय संज्ञायां भेदः नास्ति, किन्तु कर्मप्रवचनीय संज्ञा निष्ठ विधेयता निरूपिता या उद्देश्यता या निमित्तता, तो तस्यां निमित्ततायाम् उद्देश्यतायां भेदः। यथा कर्म संज्ञा केनापि सूत्रेण भवतु, किन्तु कर्म उद्दिश्य द्वितीया विधानं कर्मणि द्वितीया इति सूत्रेण भवति। एवमेव अनोः इत्यस्य कर्मप्रवचनीय संज्ञा भवति, किन्तु कर्मप्रवचनीय संज्ञायाः उद्देश्यं भिन्नं भिन्नं वर्तते। अतएव सूत्रचतुष्टयस्य निर्माणं जातम्। तो अनुशब्दस्य कर्मप्रवचनीय संज्ञा तत्तद् भिन्न भिन्न संबंधार्थ द्योतकत्वेन तत्तद् स्थले कर्मप्रवचनीय संज्ञा तत्तद् सूत्रेण भवति। एतदनन्तरम् उपशब्दः आगतः। उपशब्दस्यापि कर्मप्रवचनीय संज्ञा भवति। अत्र सूत्रं वर्तते उपोधिके। अधिकम् अत्र अधिकः कः? अधिकत्वं किं? तर्हि उक्तम् अध्यारूढ़ः। अधिकः अध्यारूढ़ः अर्थात अध्यारूढ़ रूपा या क्रिया तादृश क्रिया निरूपित संबंध विशेषस्य द्योतकः यदा उपभवति तदा उपशब्दस्य कर्म प्रवचनीय संज्ञा। अस्य सूत्रस्य यद् उदाहरणं वर्तते तेन सूत्रे तद् उदाहरणेन तेन उदाहरणेन विषयः स्पष्टः भविष्यति। तत् उदाहरणमस्ति खार्याम् उपद्रोणाः। खार्याम् उपद्रोणाः परिमाणवाचकः शब्दः खारीति वर्तते। द्रोणशब्दः अपि परिमाणवाचकः। तत्र द्रोणे खार्यापेक्षया अधिकत्वमस्ति, किन्तु
अर्थात द्रोणे खार्या खारी अध्यारूढ़ा वर्तते। कथम अध्यारूढ़ा इत्यनेन किं तात्पर्यं तर्हि विचारयन्तु। यथा पंचसंख्या अस्ति, पंचसंख्यायाम् एकत्व द्वित्व त्रित्व चतुष्टत्व संख्यायाः समाहारः विद्यते। पंचसंख्यायाम् एकत्व द्वित्व त्रित्व चतुष्टत्व संख्यायां समाहारः या अध्यारूढ़त्वं वर्तते। अर्थात पंचसंख्यायाम् अध्यारूढ़त्वं वर्तते तद न्यून संख्यानाम्। एवंच यथा न्यूनभूताः संख्याः पूर्व संख्याः उत्तर संख्यायाम् अध्यारूढ़त्वं वर्तते तद्वदेव अत्रापि खार्याम् उपद्रोणाः। द्रोणस्य मानम् अधिकमस्ति, अर्थात कल्पना मात्र कल्पना क्रियतां यत् द्रोणस्य मानं 20 किलोमानात्मकं। खार्याः मानं वर्तते 18 किलोलमानं किल उन्मानम्। एवं रीत्या 20 किलोलमान अंतर कुक्षि प्रविष्टः एव वर्तते 18 किलोलमानम् इति। अतः 20 18 संख्यायाः अध्यारूढ़त्वं वर्तते। एवमेव खार्याम् उपद्रोणः इत्यत्र द्रोणे खार्याः अध्यारूढ़त्वं वर्तते। अर्थात द्रोण कुक्षि प्रविष्टः एव खारी। तो यत्र यस्यां कुक्षौ यस्य प्रवेशः तस्यैव कर्म प्रवचनीय संज्ञा। यस्यां कुक्षौ यस्य प्रवेशः तस्यैव कर्म प्रवचनीय संज्ञा। यथा द्रोण कुक्षौ खार्याः प्रवेशः अतः खारी अध्यारूढ़ा वर्तते द्रोणे। एवंच अध्यारूढ़ क्रिया निरूपितं यः संबंधः तत्संबंध विशेषस्य द्योतकः अत्र विद्यते उप इति। एवंच उप इत्यस्य कर्म प्रवचनीय संज्ञा भवति। अत्र कर्म प्रवचनीय संज्ञायाः फलं द्वितीया विभक्तिः नास्ति, अत्र सप्तमी वर्तते। उपोधिक्य यस्मादधिकम् इत्यनेन सूत्रेण कर्म प्रवचनीय संज्ञाम् उद्दिश्य सप्तमी विभक्ति जाता। अतः अत्र कर्म प्रवचनीय संज्ञायाः फलं सप्तमी विभक्ति इति। पंचमं कर्म प्रवचनीयस्य पंचमं कर्म प्रवचनीय संज्ञा विधायकं पंचमं सूत्रं वर्तते अपरिवर्जने। वर्जन इत्यस्य अर्थः कः अस्ति? दैशिक संबंधाभावः। वर्जनं परित्यज्य, तो किम् अस्ति परित्यागः? तेन सह संबंधाभावः एव परित्यागः। अतः वर्जनम् इत्यत्र दैशिक संबंधाभावः। दैशिक संबंधाभाव रूपाया क्रिया तस्याः क्रियायाः द्योतकः यदा अपरिच भवति तदा अपपर्योः कर्म प्रवचनीय संज्ञा। यथा त्रिगर्तेभ्यः अथ च अपरिवर्जने इत्यनेन सूत्रेण यदा कर्म प्रवचनीय संज्ञा तदा पंचम्यपांग परिभिः इत्यनेन सूत्रेण पंचमी विभक्तिः भवति, द्वितीया विभक्तिः न भवति। अतः अस्य उदाहरणं वर्तते त्रिगर्तेभ्यः वृष्टः देवः। त्रिगर्तेभ्यः, त्रिगर्तः किमस्ति? कश्चन देशविशेषः। अर्थात देवः त्रिगर्त देशं परित्यज्य वृष्टिः कृता। देवः त्रिगर्त देशं परित्यज्य वृष्टिः कृता। अतः अत्र वृष्टेः त्रिगर्त
देशेन सह संबंधः न जातः। अतः वर्जन पदार्थः कः? दैशिक संबंधाभावः। तो त्रिगर्त्र देशेन सह वृष्टेः संबंधाभावात् वर्जन रूपः अर्थः प्रतीतः। तेन वर्जन रूपार्थ बोधनेन अपि अथ च परि इत्यस्य कर्म प्रवचनीय संज्ञा कर्म प्रवचनीय पंचम्यपांग परिभि इत्यनेन सूत्रेण च द्वितीया पंचमी विभक्ति जाता। षष्ठम सूत्रम वर्तते आंग मर्यादा वचने। आंग इत्यस्य कर्म प्रवचनीय संज्ञा भवति मर्यादा वचने। वचनम इत्यस्य कथनम। यदा मर्यादा रूपः अर्थः भवति तदा आंग इत्यस्य कर्म प्रवचनीय संज्ञा। अत्र आपाटिल पुत्रेभ्यः आपाटिलात् वृष्टिः जाता। आपाटिलात् वृष्टिः जाता। तत्र आंग मर्यादा विविध्योः इत्यनेन सूत्रेण इत्यस्मिन् सूत्रे यह मर्यादा शब्दः आगतः, यश्च अविविधि शब्दः आगतः। वस्तुतः तत्र तयोः पदार्थयोः कः अर्थः इति विचार्यमाणे तम अभिव्याप्य यत्र कार्यं भवति कार्यं जातं तदा अविविधि, तत् परित्यज्य यत्र कार्यं भवति सा मर्यादा। अर्थात मर्यादा अर्थेपि परित्याग रूपः वर्जन रूपः अर्थः आगतः। एवंच मर्यादा वर्जनयोः समानार्थकत्वं स्थूल दृष्ट्या प्रतीयते। तो यदि मर्यादा शब्दस्यापि वर्जन एव अर्थः तदा तदेव सूत्रे आंग इत्यस्यापि उपादानं कर्तव्यं। तेनैव सूत्रेण कर्म प्रवचनीय संज्ञा भविष्यति। आंग मर्यादा वचनीति सूत्रस्य का आवश्यकता तदा विचारयतु। उदाहरणेनैव सुस्पष्टं भवति विषयः। उदाहरणेनैव विषयः सुस्पष्टः भवति। विचारयन्तु। आपाटिलात् वृष्टिः जाता या आमथुरात् वृष्टिः जाता इति उदाहरणं वर्तते मर्यादांगवचने। मर्यादा आंग मर्यादा वचने इत्यस्य। त्रिगर्तेभ्यः देवः प्रावर्षत् इति। तत्र त्रिगर्तेभ्यः वृष्टिः अथ च आमथुरात् वृष्टिः इत्युभयोर उदाहरणम्। तत्र भेदः कृतः वर्तते यत् यः वक्ता यस्यां दिशि वर्तते तस्यां दिशि ये देशाः सन्ति तान् देशान् परित्यज्य अन्येषु देशेषु वृष्टेः सम्बन्धः। अर्थात् यस्यां दिशि ये देशाः तेषु देशेषु या तैः देशैः सह वृष्टेः सम्बन्धाभावः इति वर्जने इत्यस्य अर्थः। मर्यादा इत्यस्य अर्थः अयं वर्तते। मर्यादायाः इदं तात्पर्यं वर्तते यद् यः वक्ता एतद् वाक्योच्चारयिता यः वक्ता तद् वक्तुः यद्देशेन सह सम्बन्धः यद्देशे अवस्थितः सः वक्ता तद्देशस्यैव परित्यागः जातः न तु तस्याः दिशः। तस्याः दिशः परित्यागः न जातः, मात्र तद्देशस्य परित्यागः जातः। वर्जने अर्थे तस्याः दिशः परित्यागो जातः न तु मात्र देशस्य। अयमेव भेदः वर्तते
मर्यादा अथ च वचने मर्यादा अथ च वर्जने इत्ययोः पदार्थयोः इति षष्ठं सूत्रमस्ति। एवं रीत्या लक्षणेत्थम इत्यादितः आरभ्य अधिरीश्वरे इति यावत् अन्यानि अपि सूत्राणि सन्ति। यैः सूत्रैः कर्मप्रवचनीय संज्ञा भवति। कर्मप्रवचनीय संज्ञायां संजातायां द्वितीया सप्तमी पंचमी अथ च उपसर्ग संज्ञायाः बाधः उपसर्ग संज्ञायाः बाधः फलं सत्त्वाभावः इत्यादि। अतः समयः अधिकः जातः। अतः समेषां सूत्राणाम् उदाहरणपूर्वक विषयस्य स्पष्टीकरणं न संभवति। अतः अत्र अद्य अत्रैव विरमामि। धन्यवादाः।